ఓం శ్రీ మహాగణాధిపతయే నమః. శ్రీ మహాసరస్వత్యై నమః. శ్రీ గురుభ్యో నమః. హరి ఓం. అథ పితృస్తోత్రం బ్రహ్మకృతం. ఓం బ్రహ్మోవాచ. నమః పిత్రే జన్మదాత్రే సర్వదేవమయాయ చ సుఖదాయ ప్రసన్నాయ సుప్రీతాయ మహాత్మనే సర్వయజ్ఞస్వరూపాయ స్వర్గాయ పరమేష్ఠినే సర్వతీర్థావలోకాయ కరుణాసాగరాయ చ నమః సదాశుతోషాయ శివరూపాయ తే నమః సదాపరాధక్షమినే సుఖాయ సుఖదాయ చ దుర్లభం మానుషమిదం येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः. तीर्थस्नानतपोहोमजपादीनु यस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः. यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः. इदं स्तोत्रं पितृः पुण्यं यः पठेतु प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञत्वादिवाञ्छितं नानापकर्म कृत्वापि यस्तौति पितरं सुतः सध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितृप्रीतिकरैर्नित्यं सर्वकर्माणि यथार्हति इति बृहद्धर्मपुराणान्तर्गत ब्रह्मकृतपितृस्तोत्रं सम्पूर्णम्. ओं ब्रह्मोवाच. नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदापराधक्षमिने सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः. तीर्थस्नानतपोहोमजपादीनु यस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः. यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः. इदं स्तोत्रं पितृः पुण्यं यः पठेतु प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञत्वादिवाञ्छितं नानापकर्म कृत्वापि यस्तौति पितरं सुतः सध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितृप्रीतिकरैर्नित्यं सर्वकर्माणि यथार्हति इति बृहद्धर्मपुराणान्तर्गत ब्रह्मकृतपितृस्तोत्रं सम्पूर्णम्. ओं ब्रह्मोवाच. नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदापराधक्षमिने सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः. तीर्थस्नानतपोहोमजपादीनु यस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः. यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः. इदं स्तोत्रं पितृः पुण्यं यः पठेतु प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च
स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञत्वादिवाञ्छितं नानापकर्म कृत्वापि यस्तौति पितरं सुतः सध्रुवं प्रविधायैव प्रायश्चित्तं सुखी भवेत् पितृप्रीतिकरैर्नित्यं सर्वकर्माणि यथार्हति इति बृहद्धर्मपुराणान्तर्गत ब्रह्मकृतपितृस्तोत्रं सम्पूर्णं। सर्वे जनाः सुखिनो भवन्तु, लोकाः समस्ताः सुखिनो भवन्तु। ओं नमः शिवाय।